वेदस्य तत्त्वमखिलं विनिवेदयन्तं वेदान्तसारनिकरं प्रतिपादयन्तं काञ्चीस्थशङ्करमठं परिमण्डयन्तं काञ्चीस्थशङ्करमठं परिमण्डयन्तं श्रीचन्द्रशेखरगुरुं प्रणमामि सन्तं श्रीचन्द्रशेखरमहं प्रणमामि सन्तं वेदस्य तत्त्वमखिलं विनिवेदयन्तं वेदान्तसारनिकरं प्रतिपादयन्तं काञ्चीस्थशङ्करमठं परिमण्डयन्तं काञ्चीस्थशङ्करमठं परिमण्डयन्तं श्रीचन्द्रशेखरगुरुं प्रणमामि सन्तं श्रीचन्द्रशेखरमहं प्रणमामि सन्तं वेदस्य तत्त्वमखिलं विनिवेदयन्तं वेदान्तसारनिकरं प्रतिपादयन्तं काञ्चीस्थशङ्करमठं परिमण्डयन्तं काञ्चीस्थशङ्करमठं परिमण्डयन्तं श्रीचन्द्रशेखरगुरुं प्रणमामि सन्तं श्रीचन्द्रशेखरमहं प्रणमामि सन्तं वेदस्य तत्त्वमखिलं विनिवेदयन्तं वेदान्तसारनिकरं प्रतिपादयन्तं काञ्चीस्थशङ्करमठं परिमण्डयन्तं काञ्चीस्थशङ्करमठं परिमण्डयन्तं श्रीचन्द्रशेखरगुरुं प्रणमामि सन्तं श्रीचन्द्रशेखरमहं प्रणमामि सन्तं वेदस्य तत्त्वमखिलं विनिवेदयन्तं वेदान्तसार